श्रीलक्ष्मीस्तोत्रम्। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वये त्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी। सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमम्। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वये त्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीसंस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यत् न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमम्। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं। विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासन गतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरां ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च। त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशुन्ना विभूषणम्। त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः। त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः। कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान्। स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणाः। पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं शक्ता गुणाञ्जिह्वापि वेधसः। प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं। शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे। वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं। त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे। स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन। दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः। मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः। देवराज्ये स्थितो देवीं तुष्टावब्जकरां ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां। श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां। पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां। वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहम्। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी। सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने। आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च। सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमम्। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः। अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं। विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं। भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं। देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता। त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं। मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशुन्ना विभूषणम्। त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः। त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः। कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान्। स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः। पराङ्मुखी जगद्धात्री यस्य तं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः। प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं। शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे। वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं। त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे। स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन। दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः। मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः। देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां। श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां। पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां। वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी। सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने। आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च। सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः। अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं। विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं। भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं। देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता। त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं। मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं। त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः। त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः। कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान्। स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः। पराङ्मुखी जगद्धात्री यस्य तं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः। प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं। शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे। वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी। वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वये त्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोऽस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः। देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं। का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्य गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां। शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं। त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वये त्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं। मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये। सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले। त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं शक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षी मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे। वरं विडीष्व यस्विस्तो वरदाहं तवागता वरदा यदि मे देवी वारार्हो यदि वाप्यहं। त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिः पिता। त्वये त्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथाः सर्वपावनी मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरान्ततः। नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं। त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती। यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी। आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्यै गदाहृदः। त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं। दारः पुत्रास्तथागार। सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणं त्यजेथा मम देवस्य विष्णुर्वक्षस्थलालये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् ससुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीस्व यस्विस्तो वरदाहं तवागता वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः स्तोत्रेण यस्तथैतेन तुष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम त्रैलोक्यं त्रिदशश्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यत् न तस्याहं भविष्यामि पराङ्मुखिः। सिंहासनगतः शक्रः सम्प्राप्य त्रिदिवं पुनः देवराज्ये स्थितो देवीं तुष्टावब्जकरां ततः नमस्ते सर्वलोकानां जननीमब्जसम्भवां श्रियमुन्निद्रपद्माक्षी विष्णुवक्षस्थलस्थितां पद्मालया पद्मकरां पद्मपत्रनिभेक्षणां वन्दे पद्ममुखीं देवी पद्मनाभप्रियामहं त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूर्तिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवीं त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनिस्तिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपे त्वय्यद्देवी पुरीतमं का त्वन्या त्वामृते देवी सर्वयज्ञमयं पुनः अध्यास्ते देवदेवस्य योगिचिन्त्य गदाहृदः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायं भव त्वयेदानीं समेधितं दारः पुत्रास्तथागार सुहृद्धान्यधनादिकं भवन्ते तन्महाभागे नित्यं त्वद्विषणानृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखं देवी त्वद्दृष्टिदृष्टानां पुरुषाणां न दुर्लभं त्वं माता सर्वलोकानां देवदेवो हरिः पिता त्वयेत्वद्विष्णुना चाम्ब जगद्व्याप्तं चराचरं मानः कोशं तथा गोष्ठं मा गृहं मा परिच्छदं मा शरीरं कलत्रं च त्यजेथः सर्वपावनी। मा पुत्रान्ना सुहृद्वर्ग मा पशून्ना विभूषणम्। तजेथा मम देवस्य विष्णुर्वक्षस्थलालये सत्त्वेन सत्यशौचाभ्यां तथा शीलादिभिर्गुणैः त्यजन्ते ते नरा सद्यः सत्यक्ता ये त्वया मले त्वया विलोकिताः सद्यः शिलाद्यैरखिलैर्गुणैः कुलैश्वर्यश्च युज्यन्ते पुरुषाः निर्गुणा अपि। सश्लाघ्यः स गुणी धन्यः स कुलीनः स बुद्धिमान् स सुरः स च विक्रान्तो यस्त्वया देवि वीक्षितः। सद्यो वैगुण्यमायान्ति शिलाद्याः सकला गुणः पराङ्मुखी जगद्धात्री यस्य त्वं विष्णुवल्लभे। न ते वर्णयुतिं सक्ता गुणाञ्जिह्वापि वेधसः प्रसीद देवि पद्माक्षि मास्मांस्त्याक्षिः कदाचन। एवं श्रीः संस्तुता सम्यक् प्राह देवी शतक्रतुं शृण्वतां सर्वदेवानां सर्वभूतस्थिता द्विज। परितुष्टास्मि देवेश स्तोत्रेणानेन ते हरे वरं विडीष्व यस्विस्तो वरदाहं तवागता। वरदा यदि मे देवी वारार्हो यदि वाप्यहं त्रैलोक्यं न त्वया त्याज्य मे समेस्तु वरः परः। स्तोत्रेण यस्तथैतेन स्तोष्यस्तब्धिसम्भवे स त्वया न परित्याज्यो द्वितीयोस्तु वरो मम। त्रैलोक्यं त्रिदश श्रेष्ठ न सन्त्यक्ष्यामि वासन दत्तो वरो मया यस्ते स्तोत्राराधनतुष्टया। यश्च सायं तथा प्रातः स्तोत्रेणानेन मानवः मां स्तोष्यति न तस्याहं भविष्यामि पराङ्मुखिः। इति श्री लक्ष्मीस्तोत्रं सम्पूर्णम्।